रागादिरोगान् सततानुषक्तान् अशेषकाय प्रसृतान् शेषान् औत्सुक्यमोहारतितान् जख्यान् यो पूर्ववैद्याय नमोऽस्तु तस्मै। अथातो द्रव्यादिविज्ञानीयमध्यायं व्याख्यास्यामः। इति हस्माहुरात्रयादयो महर्षयः। द्रव्यमेव रसादीनां श्रेष्ठं ते हि तदाश्रयाः। पञ्चभूतात्मकं तत्तु क्षमामधिष्ठाय जायते। अम्बुयोन्यग्निपवन नभसाम समवायतः तन्निवृत्तिर्विशेषश्च व्यपदेशस्तु भूयसा। तस्मात् नैकरसं द्रव्यं भूतसङ्घातसम्भवात् नैकदोषास्ततो रोगात् तत्र व्यक्तो रसः स्मृतः। अव्यक्तोऽनुरसः किञ्चित् अन्ते व्यक्तोऽपि चेष्यते। गुर्वादयो गुणा द्रव्ये पृथिव्यादौ रसाश्रये। रसेषु व्यपदिश्यन्ते साहचर्योपचारतः। तत्र द्रव्यं गुरुस्थूल स्थिरगन्धगुणोल्बणं पार्थिवं गौरवस्थैर्य सङ्घातोपचयावहं। द्रवशीतगुरुस्निग्ध मन्दसान्द्ररसोल्बणम् आप्यं स्नेहविषयन्त क्लेदप्रह्लादबन्धकृत् रूक्षतीक्ष्णविशद सूक्ष्मरूपगुणोल्बणम् आग्नेयं दाहभावर्ण प्रकाशपचनात्मकं वायव्यं रूक्षविशद लघुस्पर्शगुणोल्बणम् रौक्ष्यलाघवशौपैषद्य विचारग्लानिकारकं नाभसं सूक्ष्मविशद लघुशब्दगुणोल्बणम् सौशर्यलाघवकरं जगत्येवं मनौषधं न किञ्चित् प्रत्यते द्रव्यं वशनानार्थयोगयोः। द्रव्यं मूर्ध्वगमं तत्र प्रायोऽग्निपवनोट्टकम् अधोगामी च भूयिष्ठं भूमितो यगुणाधिकम्। इति द्रव्यं रसान्भेदै उत्तरत्रोपदेक्ष्यते। वीर्यं पुनर्वदन्ति के गुरुस्निग्धं हिमं मृदु लघुरुक्षोक्ष्णतीक्ष्णं च तदेवं मतमष्टधा। चरकस्त्वाह वीर्यं तत् क्रियते येन या क्रिया। नावीर्यं कुरुते किञ्चित् सर्वा वीर्यकृता हि सा। गुर्वादिश्येव वीर्याख्या तेनान्यवर्धतेति वर्णयति। नावीर्यं कुरुते किञ्चित् सर्वा वीर्यकृता हि सा। गुर्वादिष्वेव वीर्याख्या तेनान्वर्धेति वर्ण्यते। समग्रगुणसारेषु शक्त्युत्कर्षविवर्तिषु व्यवहाराय मुखत्वात् विहग्रग्रहणादपि। अतश्च विपरीतत्वात् सम्भवत्यपि नैव सा। विवक्ष्यते रसाद्येषु वीर्यं गुर्वादयो ह्यतः। उष्णं शीतं द्विधैवान्ये वीर्यमाचक्ष्यतेऽपि च। नानात्मकम् अपि द्रव्यम् अग्निशोमौ महाबलौ। व्यक्ताव्यक्तं जगत्येव नातिक्रामति जातुचित्। तत्रोष्णं भ्रमदृढग्लानि स्वेददाह आशुपाकिताः। शमं च वातकफयोः करोति शिशिरं पुनः। ह्लादनं जीवनं स्तम्भं प्रसादं रक्तपित्तयोः। जठराग्नेनाग्नियोगाद्य उद्देति रसान्तरम्
रसानां परिणामान्ते सविपाक इति स्मृतः स्वादुः पटुश्च मधुर अम्लं पच्यते रसः तिक्तोष्णकषायाणां विपाकः प्रायशः कटुः रसैरसैतुल्यफलस्तत्र द्रव्यं शुभाशुभं किञ्चित् रसेन कुरुते कर्मपाकेन चापरं गुणान्तरेण वीर्येण प्रभावेणैव किञ्चिनः यद्द्रव्ये रसादीनां बलवत्वेन वर्तते अभिभूयेतरांस्तत् कारणत्वं प्रपद्यते विरुद्धगुणसंयोगे भूयसाल्पं हि जायते रसं विपाकस्तवीर्यं प्रभावस्तान्यपोहति बलसाम्ये रसादीनाम् इति नैसर्गिकं बलम् रसादिसात्म्ये तत्कर्म विशिष्टं तत्प्रभावजं दन्तीरसाद्यैस्तुल्येऽपि चित्रकस्य विरेचनी मधुकस्य च मृद्विका घृतं क्षीरस्य दीपनम् इति सामान्यतः कर्म द्रव्यादीनां पुनश्च ततः विचित्रप्रत्यारब्ध